स्मृतापि तरुणातपं करुणया हरन्ति नृणाम् अभङ्गुरतनुत्क्षां वलयिता शतैर्विद्युतां कलिन्दगिरिनन्दिनी तटसुरद्रुमालम्बिनी मदीयमतिचुम्बिनी भवतु कापि कादम्बिनी। रसगंगाधरस्य प्रथमाननस्य उत्तमकाव्यस्य प्रकरणं वर्तते। इदम् उत्तमं काव्यं प्राचीनैः आचार्यैः मध्यमं गुणीभूत व्यंग्यं च व्यपदिश्यते, किन्तु पंडितराज मते इदम् उत्तमम् अस्ति। यस्मिन् काव्ये आन्तरालिकं व्यंग्यं मध्यवर्ती व्यंग्यं वाच्यापेक्षया अप्रधानमेव भवति, किन्तु चमत्कारी भवति, तत् काव्यम् उत्तमम् उच्यते। अस्य उदाहरणं दत्तं राघव विरह ज्वाला इत्यादि पद्यम्। अस्मिन् पद्ये कपिकर्तृकः हनुमद् विषयकः कोपः वाच्यार्थः अस्ति। अयं वाच्यार्थः असंगतः प्रतीयते, यतो हि हनुमन्तं प्रति कपिभिः क्रियमाणस्य कोपस्य किमपि प्रसिद्धं कारणं नास्ति। तर्हि कोपस्य कारणं किं वर्तते इति यदा निमित्तम् अन्विष्यते तदा निमित्तं भवति जानकी कुशलावेदनेन राघवः शिशिरीकृतः। जानकी कुशलं श्रुत्वा भगवान् रामः शीतः जातः। विरहाग्निः तस्य शान्तः। यद्वशात् सह्यशैलशिखरे उष्णता गता शिशिरकाले कपयः शैत्यम् अनुभूतवन्तः। अतः हनुमते ते कुप्यन्ति यत् अस्मिन् शिशिर एव काले भवता जानकी संदेशः किमर्थं श्रावितः इति। अत्र यः व्यंग्यार्थः वर्तते स कपिकर्तृक कोपरूपस्य वाच्यार्थस्य साधकः अस्ति। अतः साधकत्वेन वाच्य साधकत्वेन जानकी कुशल कथन रूपः
यह वर्तते व्यंग्यार्थः स अप्रधानं भवति, सः अंगं भवति। एवं वाच्य साधकत्वेन व्यंग्यार्थस्य अंगता अस्ति, यतः तत्र वाच्यापेक्षया अप्राधान्यम् एव वर्तते। इदं व्यंग्यं चमत्कारी अस्ति। अतः जानकी कुशल कथन रूपे व्यंग्यार्थे वाच्यापेक्षया अप्राधान्यम् अपि वर्तते, एवं च चमत्कारित्वम् अपि वर्तते। अतः एतादृशं काव्यम् उत्तमम् उच्यते। एतत् सर्वं गतदिने विचारितम्। अद्य अग्रिमः ग्रन्थः वर्तते। तत्र एका शंका उत्थाप्यते, जिज्ञासा भवति यत् यदि व्यंग्यं वाच्यस्य साधकत्वेन अप्रधानं भवति, तेन उत्तम काव्यत्वं तत्र स्वीक्रियते, तदा तु उत्तमोत्तम काव्यस्य उदाहरणं यत् शयिता सविधेऽप्यनीश्वरा इति पद्यं यद् वर्तते, तत्रापि उत्तमत्वम् एव स्यात्, तदपि उत्तमं स्यात्। कथं? तत्र उक्तं शयिता सविधेऽप्यनीश्वरा सफलीकर्तुमहो मनोरथान्, दयिता दयिता ननाम्बुजं दरमीलन्नयना निरीक्षते। इति उत्तम काव्यं वर्तते। तथैव उत्तम काव्यस्य तृतीयम् उदाहरणं दत्तम् अस्ति। तल्पगतापि च सुतनुः श्वासासंगम यानसेः सम्प्रति हृदयगतं प्रियपाणिं मंदम् आक्षिपति। तो एतत् तृतीयम् उदाहरणं वर्तते। तत्र ध्वनिकाव्यत्वं पंडितराजेन स्वीकृतम्। अत्र रसः संलक्ष्यक्रमः अस्ति इत्यपि प्रतिपादितम्। नायिका स्वदयितस्य स्वहृदये स्थापितं हस्तं मंदम् आक्षिपति, शनैः स्ववक्षस्थलात् अपसारयति। अत्र आक्षेपे मान्द्यं वर्तते। नायिका कर्तृके हृदय निहित नायक कर कर्म के आक्षेपे मंदता अत्र मंद शब्देन
प्रतिपादिता। तो आक्षेपे मंदत्वं कथं वर्तते? आक्षेपगतं यत् मान्द्यं वर्तते वाच्यार्थः स रतिं विना न सिद्ध्यति। यतो हि पूर्वं सा नायिका स्वनायकस्य श्वासमात्रस्यापि संपर्कं न सोढवती, किन्तु यदा ज्ञातवती अयं श्वः प्रवासं करिष्यति, अतः प्रस्थानपूर्वरजन्यां नायकस्य हस्तं सा स्ववक्षस्थलात् आक्षिपति अपसारयति, किन्तु आक्षेपे अपसारणे मंदता वर्तते। अत्र आक्षेपगतं मान्द्यरूपं यद् वाच्यम् अस्ति तत् कस्मात् अस्ति? पूर्वं तु श्वास मात्रस्यापि संसर्गः नायिकया न सोढः। तर्हि इदमेव वक्तुं शक्यते अद्य प्रस्थानपूर्वरजन्यां नायकं प्रति तस्यां रत्याकारा चित्तवृत्तिः उदिता। रतिः जाता, प्रेम जातम्, तत्कारणात् आक्षेपे मंदता है। किंतु मुग्धा नायिका अस्ति, अतः लज्जावशात् आक्षेपं तु करोति, हस्तम् अपसारयति, किंतु तत्र मंदतायाः कारणं रतिः एव वर्तते। अत्र मान्द्यरूप वाच्यार्थस्य साधिका वर्तते रतिः, व्यंग्यभूता रतिः। संलक्षक्रमा रतिः या वर्तते सा तत्र वाच्यस्य साधिका अस्ति। तां विना वाच्यस्य सिद्धि न भवति। वाच्यं यत् वर्तते आक्षेपगतं मान्द्यं तद् व्यंग्यं रतिरूपम् अर्थं विना अनुपपन्नम् अस्ति। अतः तत्रापि रतिरूपस्य व्यंग्यस्य वाच्य साधकत्वेन अप्रधानता जाता। किंच रतिः चमत्कारिणी तत्र वर्तते। रतिः तत्र रतिरूपः व्यंग्यार्थः चमत्कारी अपि अस्ति, एवं वाच्य साधकत्वेन तत्र अप्रधानत्वम् अपि वर्तते। अतः तत्रापि उत्तम काव्यत्वम् एव स्वीकार्यम्, उत्तमत्वम् एव स्वीकार्यम्। तर्हि उत्तमोत्तमत्वं तत्र कस्मात् कारणात् स्वीकृतम्? यथा राघव विरह ज्वाला इत्यत्र जानकी कुशला वेदन रूपः वाच्यार्थः व्यंग्यार्थः वाच्यार्थस्य कोपस्य साधकत्वेन अप्रधान भूतः एवं च चमत्कारी वर्तते। तो अत्र यथा राघव विरह ज्वाला इति पद्ये यथा
उत्तम काव्यता स्वीक्रियते तथा तल्पगतापि च सुतनुः इति पद्येपि उत्तम काव्यता एव स्यात्, उत्तम काव्यता एव उचिता। तर्हि भवद्भिः रसगंगाधरकारैः उत्तमोत्तम काव्यस्य उदाहरणत्वं कथं स्वीकृतम्? उत्तमोत्तम काव्यस्य उदाहरण रूपेण तल्पगतापि च सुतनुः इति पद्यं किमर्थं प्रस्तुतम्? तत्रापि हि रतिरूपः व्यङ्ग्यार्थः आक्षेपगत मान्द्यरूपस्य वाच्यार्थस्य साधकः, अतः अप्रधानभूतः चमत्कारी च अस्ति इति पूर्वपक्षः भवति, इति शंका भवति। तल्पगतापि च सुतनुः, अत्रापि उत्तमता एव स्वीकरणीया। उत्तमोत्तमता न संभवति। एवं शंका जाता। तर्हि उत्तरम यत्र दत्तं वर्तते यत् सा मुग्धा नायिका वर्तते। मुग्धायाः स्वभावः भवति यत् सा अधिकं लज्जते, समधिक लज्जावती मुग्धा। तो मुग्धायाः एषा वर्तते प्रकृतिः स्वभावः। अतः आक्षेपे मान्द्यम यत् वर्तते तत् मुग्धा प्रकृति विरुद्धम। अतः रत्या एव तत्र आक्षेपे मान्द्यम साध्यम वर्तते। अतः तत्रापि उत्तम काव्यत्वम् इति यत् पूर्वपक्षे कथितं तत्समीचीनं नास्ति। यतो हि सा मुग्धा स्वदयितस्य श्वासस्य संपर्कमपि पूर्वं न सोढवती, किंतु तत्र सख्यः याः सन्ति ताः सख्यः अपि तां मुग्धाम् उपदेष्टुं शक्नुवन्ति यत् त्वया दयितेन सह एवं न व्यवहर्तव्यम्, तं प्रति प्रेम कुरु, एतावती लज्जा न समीचीना। एवं सखीनां यः उपदेशः वर्तते तेन उपदेशेनापि तत्र पतिनिहितहस्तस्य स्ववक्षस्थलात् अपसारणं संभवति। तो सख्युपदेशादिनापि हस्तस्य आक्षेपः संभवति, किंतु मुग्धात्वं तत्र वर्तते। अतः तत्र मान्द्यम् अस्ति।
एवं सख्युपदेशादयः ये अति चमत्कारिणः अर्थाः न सन्ति तैः अपि आक्षेपगतस्य मान्द्यस्य सिद्धि भवति। तो यत्र आंतरालिकं व्यंग्यम यद भवति तद बिना अन्येन केनापि प्रकारेण वाच्यस्य सिद्धि यदा न भवति तदैव उत्तम काव्यता मन्यते। यदि प्रकारांतरेणापि अन्येन निमित्तेनापि वाच्यार्थः संगतः भवति तर्हि तत्र उत्तमोत्तम काव्यता एव स्वीक्रियते। तत्र पंक्तयः सन्ति ननु एवं अनेन प्रकारेण राघव बिरह ज्वाला इति पद्ये यथा व्यंग्यस्य वाच्य साधकत्वेन अंगता अस्ति अप्रधानता अस्ति तथा प्राग उक्तम तल्पगतापि च सुतनुः इति पद्ये पूर्वम उक्तम प्रतिपादितम बोधितम आक्षेपगतम मान्द्यम आक्षेपम गतम मान्द्यम आक्षेपे विद्यमानम मान्द्यम मने मंदता तत् मान्द्यम अपि नववधू प्रकृति विरोधात् नवा या वधू भवति तस्याः प्रकृतिः अस्ति सा समधिक लज्जावती भवति तो समधिका लज्जा अतः आक्षेपे मंदता न करणीया। अधिका लज्जा वर्तते झटितीव हस्तः स्ववक्षस्थलात् अपसारणीयः। ते इदं मान्द्यम यत् वर्तते आक्षेपगतं तत् नववधू प्रकृति विरोधात् नवायाः नवोढायाः बद्धाः प्रकृतेः स्वभावस्य समधिक लज्जारूपस्य स्वभावस्य विरोधात् अनुपपद्यमानम् अस्ति। असंगच्छमानं वर्तते असंगतम् अस्ति तत् व्यंग्येन एव उपपाद्यते। व्यंग्येन रतिरूपेण व्यंग्येनैव तस्य आक्षेपगतस्य मान्द्यस्य उपपत्तिः सिद्धिः भवति इति कथम उत्तमोत्तमता तस्य काव्यस्य। अतः तस्य काव्यस्य तल्पगतापि च सुतनुः इति काव्यस्य उत्तमोत्तमता कथं संभवति इति चेत् तन्ननु इत्यारभ्य चेत् इति पर्यन्तं पूर्वपक्षः अस्ति। उत्तरं दीयते न। यतो हि यस्मात् कारणात् अनुदिन सख्युपदेशादिभिः अनुदिनं प्रतिदिनं सखीनां यह उपदेशादि वर्तते कि एतावती लज्जा न समीचीना
प्रियतमेन सह संगच्छस्व तस्य स्पर्शादिकं सहस्व। तस्सख्युपदेशादिभिः ये एते सख्युपदेशादयः अनतिचमत्कारिणः चमत्कारिणस्तु भवन्ति किन्तु रत्यपेक्षया अतिचमत्कारिणः न सन्ति। अतः अनतिचमत्कारिभिः अनुदिन सख्युपदेशादिभिः अपि उपपद्यमानं संगच्छमानं संगतं भवत् इदं मान्द्यमिदं इदम् आक्षेप गतं यत् मान्द्यं वर्तते तत् मान्द्यम् अन्ते रतिमेव प्रकाशयति। तो इदं मान्द्यं प्रथमचित्तचुम्बिनीं विप्रलम्भरतिं अप्रकाशयन् न प्रभवति स्वातन्त्र्येण परनिर्वृति चर्वणा गोचरताम् आधातुम्। इदं मान्द्यं वाच्यं यत् वर्तते तत् यावत् विप्रलम्भरतिं वियोग कालावच्छिन्नां रतिं यावत् न प्रकाशयति तावत् स्वतंत्र रूपेण सहृदयानंद चरवणायाः विषयः इदं मान्द्यं भवितुं नार्हति। रति प्रकाशन द्वारा एव तस्य चर्वणा विषयता आस्वाद विषयता भावना विषयता संभवति। एषा रतिः विप्रलम्भरति पूर्वं प्रतीयते तल्पगतापि च सुतनो इत्यादि पद्यम यदा पठ्यते और मंदम आक्षिपति इति कथनेन नायिकायाः चित्ते तम नायकं प्रति रतिः प्रकाशिता भवति। तब प्रथमं या चित्तं चुम्बति या चित्तवृत्ति गोचरा भवति तां विप्रलम्भरतिम् अप्रकाशयन् व्यञ्जनया अबोधयन् न प्रभवति तत् मान्द्यं स्वातन्त्र्येण प्राधान्येन पराजा वर्तते निर्वृतिः लोकोत्तरः या वर्तते आनन्दः काव्यजन्यः आनन्दः परनिर्वृतिः उच्यते। लोकोत्तरः आनन्दः उच्यते। अयं लोकोत्तरः आनन्दः लौकिके विषय संयोग जन्यानन्दापेक्षया उत्कृष्टः अस्ति किन्तु ब्रह्मानन्दापेक्षया अपकृष्टः अस्ति। मध्यवर्ती अयं यः काव्यजन्य आह्लादः वर्तते परनिर्वृतिः या वर्तते तस्याः परनिर्वृतेः चर्वणा या वर्तते आनन्दस्य अनुभवः भूयः भूयः अनुभवः यः अस्ति तस्याः परनिर्वृति चर्वणायाः गोचरतां विषयताम् आधातुम् विषयतां प्राप्तुं स्वातन्त्र्येण न प्रभवति। भावार्थः अस्ति तल्पगतापि च सुतनुः इत्यत्र मंदमाक्षिपति
इति पदम प्रयुक्तम। अनेन आक्षेपे मंदता प्रतिपाद्यते। अत्र मंदतायाः कारणं सख्युपदेशादयः अपि भवितुम् अर्हन्ति। एवं च नायकं प्रति रतिः तस्याः जाता, अतः रतिवशात् आक्षेपे मंदता आगता। त आक्षेपगतं मान्द्यं यत् वाच्यं वर्तते तत् केवलेन विप्रलम्भरति रूपेण अर्थेन न उपपाद्यते, अपितु सख्युपदेशादिनापि मान्द्यस्य उपपत्ति भवति, सिद्धि भवति। यदा सखीनाम् उपदेशं सा नायिका श्रुतवती तदा विचारितं यत् हस्तः न अपसारणीयः, किंतु मुग्धा स्वभावः वर्तते, अतः हस्तस्तु अपसार्यते तया, किंतु हस्ताप सारणे जा मंदता अस्ति, तस्याः हेतुः रतिः अपि भवितुम् अर्हति, एवं सख्युपदेशादिः अपि भवितुम् अर्हति। तो इत्थम् अत्र वाच्यस्य सिद्धिः केवलेन व्यंग्यार्थेन न भवति। अतः तत्र उत्तमोत्तम काव्यता स्वीक्रियते। सख्युपदेशादयः ये सन्ति अर्थाः ते तथा चमत्कारिणः न सन्ति। पद्यश्रवणानन्तरं सर्वप्रथमं नायिकायां रतिः तत्र प्रतीयते। तां रतिम् आक्षेपगतं मान्द्यं यत् वाच्यं वर्तते तद्व्यनक्ति तद्व्यञ्जनया बोधयति। यत्र वाच्यस्यैव ज्ञानेन चमत्कारिता अधिका भवति, वाच्यस्यैव ज्ञानेन आनन्दस्य आस्वादः भवति, आनन्दास्वादस्य विषयः स्वतंत्र रूपेण यत्र वाच्यं भवति तत्रैव उत्तमता स्वीकर्तुं शक्यते। अत्र आक्षेपगतं यत् मान्द्यं वर्तते तस्य वाच्यस्य केवलस्य ज्ञानेन परनिर्वृत्तिः न भवति, अपितु तद्वाच्यं यदा विप्रलम्भरतिं प्रकाशयति तर्हि विप्रलम्भ रत्यंगत्वेनैव यदा तद्मान्द्यं प्रतीयते तदा तत्र चमत्कारिता अस्ति। एवं वाच्यार्थः यः वर्तते मान्द्यरूपः तत्र प्राधान्यं नास्ति। मंदतायाः हि संबंधः व्यंग्येन रतिरूपेण अर्थे
नापि अस्ति एवं च सख्युपदेशादिनापि अस्ति। अतः आक्षेपगता केवला मंदता चमत्कार जनिका नास्ति। सा चमत्कार जनिका तदेव भवति यदा सा मंदता विप्रलम्भरतिं प्रकाशयन्ति। तो विप्रलम्भांगत्वेनैव प्रतीयमाना मंदता, आक्षेपगता मंदता परनिर्वृतेः आस्वादस्य विषयः भवति। आनन्दास्वादस्य मुख्यः विषयः यत्र वर्तते नायिकागता विप्रलम्भरतिः। इत्थम् आस्वाद विषयता स्वातंत्र्येण मुख्य रूपेण विशेष्यता रूपा विषयता विप्रलम्भरतौ एव अस्ति। और तत्र तु अप्रधानत्वेन मान्य रूपे वाच्यार्थे विप्रलम्भांगत्वेनैव तद्विशेषणत्वेनैव आस्वादः भवति। अतः तद्गताया वर्तते गोचरता सा विशेषणता प्रकारता इति वक्तुं शक्यते। तदेव उक्तं यत् सख्युपदेशादिभिः अपि अभ्युपपद्यमानम् इदं मान्द्यं प्रथमचित्तचुम्बिनीं विप्रलम्भरतिम् अप्रकाशयत् व्यञ्जनया अबोधयत् न भवत् प्रभवति न समर्थ भवति स्वातन्त्र्येण विप्रलम्भरतेः असंबद्धतया स्वतंत्रतया विशेष्यत्वेन परनिर्वृत्ति चर्वणां गोचरताम् आधातुम्। पुनः अग्रे उच्यते यत् यदि अयं सिद्धांत स्वीक्रियते यत् यत्र व्यङ्ग्यार्थः आन्तरालिकः व्यङ्ग्यार्थः अन्येन कारणेन सिद्धस्यापि वाच्यस्य साधकः भवति तदा तत्रापि वाच्य साधकत्वेन अंगता भवति इति यदि सिद्धान्तः स्वीक्रियते तर्हि निशेषच्युत चन्दनम् इति पद्यं यत् वर्तते तत्रापि गुणीभूत व्यङ्ग्यता एव स्यात् उत्तम काव्यता एव स्यात्। यतोहि तत्र व्यञ्जकानि यानि सन्ति निशेषच्युत चन्दनत्वादीनि यानि व्यञ्जकानि सन्ति तानि स्नानरूपेणापि पदार्थेन सिद्धानि सन्ति एवं उपभोग रूपेणापि पदार्थेन सिद्धानि सन्ति। अतः तदन्तिकमेव रन्तुं गतासि इति व्यङ्ग्यार्थेन
तेषां चन्दनच्यवनादीनां वाच्यानां सिद्धि क्रियते यानि चन्दनच्यवनादीनि स्नानेनापि सिद्धानि सन्ति। अतः तत्रापि उत्तमोत्तमता स्यात्, ध्वनिकाव्यत्वं तत्र न स्यात्। अतः अयमेव राद्धान्तः, अयमेव सिद्धान्तः निर्मातव्यः। यत् यत्र वाच्यं केनापि अन्येन उपायेन व्यंग्यं विना न सिद्ध्यति, तत्रैव उत्तम काव्यता स्वीकरणीया, तत्रैव गुणीभूत व्यंग्यता स्वीकरणीया। यत्र वाच्यं व्यंग्येनैव सिद्धं भवति, यथा राघव विरह ज्वाला इत्यत्र कपिकर्तृकः कोपः जानकी कुशलावेदन रूपेण व्यंग्येनैव सिद्ध्यति, अन्यथा तस्य कोपस्य साधकः कश्चन अन्यः उपायः नास्ति। अतः जानकी कुशलावेदन रूपः व्यंग्यार्थः केनापि अन्येन उपायेन असिद्धस्य कपिकर्तृक कोपरूप वाच्यस्य साधकतया गुणीभूतः अस्ति। वाच्यं प्रति साधकत्वेन गौणतां प्राप्तः अस्ति, अप्रधानतां प्राप्तः अस्ति। किन्तु निशेषच्युत चन्दनादौ पद्ये चन्दनच्यवनादीनि स्नानेन सिद्धानि सन्ति, स्नान रूपेण अन्येन उपायेन सिद्धानि सन्ति। तानि वाच्यानि रमणाय तदन्तिक गमन रूपः व्यंग्यार्थः अपि साधयति इति तु अन्यत्। तर्हि एष निष्कर्षः जातः यत् यत्र मध्यवर्ती व्यंग्यं तद्वाच्यं साधयति, यद्वाच्यं अन्येन उपायेन साधयितुं न शक्यते, तत्र उत्तम काव्यत्वम्। किन्तु यत्र आन्तरालिकं व्यंग्यं अन्येनापि उपायेन सिद्धस्य वाच्यस्य साधकं भवति मन्यते, तदा तत्र ध्वनित्वम् एव स्वीकार्यम्, उत्तमोत्तम काव्यत्वम् एव तत्र स्वीकरणीयम्। अन्यथा निशेषच्युत चन्दनम् इत्यत्रापि उत्तम काव्यत्वस्य प्रसंगः स्यात्। अतः तल्पगतापि च सुतनुः इत्यत्र मंदतारूपस्य वाच्यस्य साधकं सख्युपदेशादि अपि वर्तते, एवं च रतिः अपि वर्तते। रति कारणात् सा आक्षेपे विलंबं करोति, मंदतां करोति। तो अत्र या रतिः वर्तते, रति विप्रलम्भ रतिः या वर्तते, सा तदमन्दतारूपं वाच्यं साधयति, यत् सख्युपदेशादिभिः कारणान्तरैः सिद्धं वर्तते।
एवं उत्तम काव्ये उत्तमोत्तम काव्ये च ईशा व्यवस्था अस्ति। तदेव अग्रे उच्यते इत्थमेव निशेषच्युत चंदनम इत्यादि पद्येषु अपि इत्यादि पद्येषु अधमत्वादीनि वाच्यानि अधम पदेन अधमत्वम् उच्यते एवं अन्यानि वाच्यानि सन्ति। अधम शब्दस्य अधमत्वं यत् वाच्यं वर्तते तत् नायिकायाः उपेक्षा कारणादपि सिद्धम् अस्ति। पुनश्च उपभोगेनापि सद्यः कृतेन दूती संभोग रूपेण व्यंग्येनापि सिद्धं भवति। तो अधमत्वादीनि वाच्यानि व्यंग्यातिरिक्तेन अर्थेन। व्यंग्यं तत्र वर्तते रमणाय नायिकायाः समीपे गमनम् इति व्यंग्यं वर्तते। तस्मात् व्यंग्यात् अतिरिक्तः यः वर्तते, भिन्नः यः वर्तते अर्थः, तो अधमत्वस्य साधकः अन्यः अर्थः अस्ति नायिकायाः उपेक्षा। नायकेन नायिका उपेक्षिता, तो उपेक्षावशात् अर्थात पूर्व कृत दुष्कर्माणि यानि नायकेन कृतानि तानि अपि अधमत्वस्य साधकानि भवन्ति। एवं चन्दनच्यवनादीनि तो स्नानेन सिद्धानि। तो व्यंग्यम यत् वर्तते तस्मात् व्यंग्यात् अतिरिक्तः भिन्नः यः वर्तते अर्थः नायिकोपेक्षारूपः स्नानरूपः तेनापि अधमत्वादीनि वाच्यानि निष्पन्न शरीराणि सन्ति। निष्पन्नं सिद्धं वर्तते, अबाधितं वर्तते। शरीरं स्वरूपं येषां तानि निष्पन्न शरीराणि मने सिद्धानि सन्ति। तो निष्पन्न शरीराणि व्यंजकानि तत्र सन्ति। अतः न तत्रापि गुणी भावः शंकनीयः। आन्तरालिकस्य रमणाय तदन्तिक गमन रूपस्य व्यंग्यस्य गुणी भावः वाच्यं प्रति साधकत्वेन गौणता अप्रधानता न शंकनीया। संदेहस्य विषयः न करणीया। अर्थात तत्र गुणीभूत व्यंग्यस्य संशयः एव नास्ति। यतो हि अधमत्वादीनि वाच्यानि अधमत्वादी रूपः वाच्यार्थः नायिकोपेक्षा स्नान रूप कारणेनापि सिद्धानि सन्ति। अतः तल्पगतापि च सुकुनुः इत्यत्रापि आक्षेपगतस्य मान्द्यस्य व्यंग्यरूपायाः रतेः साधकत्वेपि तत्रापि गुणीभूत व्यंग्यस्य शंका न करणीया। तो इत्थमेव निशेषच्युत चंदनम इत्यादि पद्येषु अपि अधमत्वादीनि वाच्यानि व्यंग्यातिरिक्तेन अर्थेन आपाततः निष्पन्न शरीराणि सन्ति। अर्थात आपाततः यद्यपि तत्र प्रसंगादि ज्ञायते
तर्हि प्रसंगादि ज्ञानेन वक्तृबोधव्यादि वैशिष्ट्य परिज्ञानेन संभोगे नैव वाच्ये तत्र सिद्धता, माने संभोगे नैव प्राधान्येन सिद्धता आयाति, किंतु आपाततः उपरि उपरि स्थूल विचारतः तत्र अन्येनापि व्यंग्यातिरिक्तेनापि अर्थेन निष्पन्न शरीराणि व्यंजकानि इति न तत्रयपि निशेषच्युत चंदनम इत्यादौ यपि हुनि भावः इत्थम उत्तम काव्यम निरूपितम तत्र तल्पगतापि च सुतनुः इत्यत्र उत्तमतायाः शंका कृता, तस्या समाधानं विहितं नहि तत्र उत्तमोत्तमता एव वर्तते। काव्यस्य एतौ यौ द्वौ भेदौ, उत्तमोत्तम रूपः एकः भेदः, उत्तम रूपः च एकः भेदः इति द्वौ भेदौ स्तः। अत्र चमत्कारी व्यंग्यार्थः एव भवति, किंतु स व्यंग्यार्थः उत्तमोत्तम काव्ये वाच्यापेक्षया प्रधानं भवति। उत्तम काव्ये तु वाच्यापेक्षया अप्रधानं भवति, किंतु उभयत्र द्वयोः काव्ययोः व्यंग्यः एव चमत्कारी भवति, व्यंग्यः एव अर्थः आह्लादकः भवति। व्यंग्यस्य ज्ञानेन सहृदये चमत्कृतिः जायते, आनंद विशेषः जायते। अतः अग्रे उच्यते यद्यपि व्यंग्यार्थे उभयत्र चमत्कारिता अस्ति, चमत्कार जनकत्वं व्यंग्यार्थे एव समान रूपेण वर्तते। उत्तमोत्तम काव्ये उत्तम काव्ये च, किंतु तत्र व्यंग्यार्थे क्वचित अप्रधानत्वं भवति, क्वचित प्रधानत्वं भवति। यथा उत्तमोत्तम काव्ये व्यंग्यार्थे वाच्यापेक्षया अधिक चमत्कार जनकत्वं भवति एवं प्रधानत्वं च अपि भवति। तेवं व्यंग्यार्थे उत्तमोत्तम काव्ये व्यंग्यार्थे प्रधानत्वस्य चमत्कारित्वस्य च सामानाधिकरण्यं भवति। एकस्मिन् आधारे स्थितानां पदार्थानां समानाधिकरण्यं, समानः आधारः येषां ते समानाधिकरणाः उच्यन्ते। यथा एकस्मिन्नेव प्रकोष्ठे अनेके जनाः यदि निवसन्ति, त्रयः चत्वारः वा, तर्हि प्रकोष्ठ आधारः तेषां वर्तते। समानाधिकरणाः ते सन्ति और तेषु समानाधिकरण्यं भवति। तथैव उत्तमोत्तम काव्ये व्यंग्ये वाच्यापेक्ष
प्रधानत्वं चमत्कारित्वं च इति उभयं भवति। प्रधानत्वेन विशिष्टं तत्र चमत्कारित्वं भवति, किन्तु उत्तम काव्ये व्यंग्यार्थे वाच्यापेक्षया अप्रधानत्वं चमत्कारित्वं च भवति। अत्र अप्रधानत्वेन विशिष्टं चमत्कारित्वं चमत्कारजनकत्वं भवति। अतः प्रधानत्वरूपेण धर्मेण अप्रधानत्वरूपेण धर्मेण विशिष्टं चमत्कारित्वम् उभयत्र भवति। तदेव यत्र उच्यते अनयोः भेदयोः। तो काव्यस्य अनयोः उत्तमोत्तमोत्तम रूपयोः द्वयोः भेदयोः अनपह नव अनपह अनपह नव अनपह नव अनपहव अनपहनवनीय चमत्कारयोः अपहनवनीय गोपनीय आच्छादनीय चमत्कारः न ययोः तयोः। प्राधान्याभ्याम अस्ति कश्चित् सहृदय संवेद्यः विशेषः। अनयोः द्वयोः भेदयोः यत्र चमत्कारः भवति व्यंग्यार्थे, तत्र व्यंग्यार्थगतः यः चमत्कारः वर्तते स केनापि प्रकारेण अपहनवनीयः अपलपनीयः नास्ति, निषेधनीयः नास्ति। अनयोः काव्ययोः व्यंग्ये चमत्कारित्वस्य सत्त्वेन चमत्कारस्य सत्त्वेन अनयोः काव्ययोः अपि चमत्कारः भवति, किन्तु व्यंग्यगतेन प्राधान्येन उत्तमोत्तम काव्ये प्राधान्येन उत्तम काव्ये अप्राधान्येन च कश्चित् विशेषः अस्ति। स विशेषः किं प्रमाणकः, केन प्रमाणेन बोद्धुं शक्यते यत् अत्र विशेषः अस्ति, तर्हि उच्यते सहृदय संवेद्यः स विशेषः अस्ति। इमौ द्वौ काव्यभेदौ स्तः, अत्र उभयत्र चमत्कारः अस्ति। यतो हि व्यंग्ये चमत्कारिता भवति, स चमत्कारः भिन्नः अस्ति। उत्तमोत्तम काव्यगते व्यंग्यार्थे चमत्कार जनकता भिन्ना वर्तते। अतः तस्मिन् काव्ये चमत्कार जनकता चमत्कारिता चमत्कारः
भिन्नः अस्ति। यतो हि तत्र व्यङ्ग्ये प्रधानत्वस्य सम्बन्धः वर्तते, किन्तु उत्तम काव्ये यत्र अपि चमत्कारः अनुभूयते तत्र स चमत्कारः कश्चित् भिन्नः वर्तते। यतो हि चमत्कारजनके आन्तरालिके व्यङ्ग्ये अप्रधानत्वस्य वाच्यापेक्षा प्रधानत्वस्य संसर्गः अस्ति, समानाधिकरण्यम् अस्ति तत्र। अतः सहृदय संवेद्यः स विशेषः अस्ति। इत्थम् उत्तम काव्यस्य उदाहरणं दत्तम्। यत्र काव्ये व्यङ्ग्यार्थे वाच्यापेक्षया अप्राधान्यमेव भवति, चमत्कारित्वं च भवति, चमत्कार कारणत्वं च व्यङ्ग्ये भवति। यत्र वाच्यस्य केवलेन व्यङ्ग्येनैव सिद्धिः तत्र उत्तमता, किन्तु यत्र वाच्यस्य सिद्धिः प्रकारान्तरेणापि भवति तत्र व्यङ्ग्यस्य वाच्य साधकत्वेपि अंगता न स्वीक्रियते। उत्तमोत्तम काव्यमपि चमत्कारवत् भवति, उत्तम काव्यमपि चमत्कारवत् भवति, किन्तु चमत्कारजनकं यत् व्यङ्ग्यं भवति तत्र व्यङ्ग्ये उत्तमोत्तम काव्ये प्रधानत्वं भवति, उत्तम काव्ये तु अप्रधानत्वं भवति। तस्मात् कारणात् व्यङ्ग्यस्य प्राधान्याभ्यां कश्चित् सहृदय संवेद्यः विशेषः अस्ति। इत्थम् उत्तम काव्यस्य लक्षणम् उदाहरणं तल्पगतापि च सुतनुः इत्यत्र ध्वनित्वस्य शंका समाधानं च प्रतिपादितम्।